നമസ്തേ. സമൃദ്ധി വാർത്താः श्रूयन्तां प्रवाचकः डॉक्टर मारार्जी. कण्णूर समाजे चेरुकुन्न ग्रामे किळुन्नदेशे बेन्दी इति भवने शनिवासरे सञ्जात उग्रस्फोटने एकः हतः. गृहं सम्पूर्णं विनष्टं च आसीत्. समीपस्थानां चतुर्णां गृहाणां च स्फोटने नाशाः अजायन्त. स्फोटकवस्तूनां निर्माणार्थं सज्जीकृत स्फोटकरसायनमेव स्फोटनस्य हेतुः इति मन्यते. गृहात् स्फोटकवस्तूनां निर्माणार्थं सज्जमानसामग्र्यः दृष्टाः सन्ति. शनिवासरे प्रभाते 1.50 घण्टा समये एव स्फोटनमजायत. हतस्य मुहम्मद् हम्साम् इत्यस्य स्यालस्य अनूप् मालिक् नामधेयस्य निग्रहणं रक्षिपुरुषाः न्यवेदयन्. स्फोटनदेशात् पलायितः सः काञ्गाड् देशे गन्तुकामः आसीत्. अमेरिका राष्ट्रस्य अध्यक्षस्य डोनाल्ड् ट्रम्प् महोदयस्य वाणिज्यकरं विरुद्ध्य सञ्चरन् भारतराष्ट्रप्रधानमन्त्री श्री नरेन्द्रमोदी महोदयः ऑगस्ट मासस्य अन्तिमे दिने चैनाराष्ट्रं प्राप्तः अस्ति. 7 वर्षात् परमेव मोदी शी जिन्पिङ्ग् साक्षात्कारः समागतः भविष्यति. टियाञ्जिन् नगरे समापन्न शाङ्घाय् सहकारी संघस्य वार्षिकशिखरसम्मेलने स्वस्य सान्निध्यं निदधातुमेव प्रधानमन्त्री श्री नरेन्द्रमोदी तत्र गतः अस्ति. 20 लोक नेतारः तत्र शिखरसम्मेलने भागं भजिष्यन्ते. US निर्यातवाणिज्यकरं प्रतिरोद्धुमेव चैना, जपान्, रष्या प्रभृति दक्षिणेष्या राज्यैः सह मिलित्वा नववित्तसहयोगं कृत्वा वितरणशृङ्खलाः निक्षेपाश्च संवर्धयितुमेव भारतराष्ट्रस्य पदच्छेदः. धन्यवादः.